चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नंदा शक्ति रक्तदंतिका बीजम् अग्निस्तत्वं ऋग्वेद स्वरूपम श्री महाकाली प्रीत्यर्थम प्रथम चरित्र जपे विनियोगः। ओम खड्गं चक्रगदे सुचापपरिघं स्थूलं भुशुण्डिं शिरः शंखं संदधतिं करे स्त्रीनयनां शर्वाङ्गभूषाभृताम् नीलाश्मद्युतिमास्यपाददशकां सेवे महाकालिकां यामास्तोत्स्वपिते हरो कमलजो हन्तुं मधुकैटभम्। ओम नमः चंडिकायै। ओम ऐं मार्कण्डेय उवाच शावर्णिः सूर्यतनयो यो मनुः कथयतिष्टमः निशामय तदुत्पत्तिं विस्तरादगततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागो शावर्णिरस्तनयो रवे श्वारोचशन्तरे पूर्वं चैत्रवंशसमुद्भवः शूरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रा निवोरशान् बभूवुः शत्रवो भूपा कोला विध्वंसनिस्तता ततस्थो कञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने प्रधानो मे शूरहस्ति सदा मदः मम वैरीव संयातः कानुभोगानुप्लप्स्यते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यगव्यशीलैस्तु कुर्वद्भिः सततं वयं सञ्चितः शोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः स्वपृष्टस्तेन कतस्त्वं भो हेतुश्चागमनेत्रकः स्वशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच शतं वैश्या प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारे निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्विपुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं न सद्वृत्ता दुर्वृत्ता किं नु मे सुता राजोवाच योर्निरस्तो भवं लुब्धोय पुत्रदारादिर्धने तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः
किं करोमि न वध्नामि मम निष्ठुरतां मनः येह संत्यज्य पितृस्नेहं धनलोभधैर्यनिराकृतः पति स्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानान्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्त्वेष प्रीतिसु निष्ठुरम् मार्काण्डेय उवाच ततस्तो सहितो विप्रो तं मुनिः समुपस्थितो समाधिर्नाम वैश्योषो स च पार्थिव सत्तमः कृत्वा तूतो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाः कश्चित् चक्ररतुर्वैश्य पार्थिवो राजोवाच भगवन् स्वामहं प्रष्टुर्मिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गे स्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमो अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्जितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो दृष्टदोषोऽपि विषये मम त्वाकृष्टमानसो तत्किमेतन्महाभागो यन्मोहो ज्ञानिनोरपि ममास्या च भवेत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ते समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किन्तु तेनो हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथो भयो ज्ञानेऽपि सति पश्येतान् पतङ्गं छावचंचशो कन्मोक्षान्द्रितान् मोहात् पीडयामानानपि क्षुधा मानुषा मनुजव्याघ्र शाभिलाषा श्रुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यते तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरश्चेषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृत्य मोहाय महामाया प्रियच्छति तया विसृज्यते विश्वं जगते तच्चराचरं शेषा प्रसन्ना वरदा निर्णां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातने संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यं भवान् ब्रवीति कथमुत्पन्ना सा कर्मस्याश्च किं द्विजो यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वरः ऋषिर्वाच नित्येव सा
जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकार्णविकृते आस्तीर्यसे समभजत कल्पं ते भगवान् प्रभो तथा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णु कर्णमलोद्भूतो हन्तुं ब्रह्मानमुद्यतो स्वनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रो प्रोषोक्तं च जनार्दनम् तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिर्नेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका शुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयेतद्धार्यते विश्वं त्वयेतत् सृज्यते जगत् त्वयेतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपं ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीशत्वमीश्वरी त्वं ह्रीशत्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खङ्गिनी चापिनी बाणभुसुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सद्सद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्या जगत्पत्यातियो जगत् सोऽपि निद्रावसंनीतः कतस्त्वं स्तोतुमिहेश्वरः विष्णोः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वं कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैश्वर्योदारैर्देवी संस्तुता मोहयेतो दुराधर्षावसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नीयतामुच्यतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरो ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रस्या नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थो
ब्रह्मणो व्यक्तजन्मनः उतस्थो स च जगन्नाथस्तथा मुक्तो जनार्दनः एकार्णवे हि शयनात्ततः स ददर्शे ददृशे चतो मधुकैटभो दुरात्मानावती वीर्यपराक्रमो क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां यो युधे भगवान् हरिः पंचवर्षसहस्राणि बाहु प्रहुरनो विभो तावप्यति बलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरेशमत्तो वीयतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्भिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जहेन यत्रोर्विसलिलेन परिप्लुता ऋषिरुवाच तथैत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओम श्री मार्कांडे पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये प्रथमो ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोस्तुते देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि ॐ विद्यावन्तं यशस